ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಒಂದು ಅತ್ಯಂತ ಶುಭ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ದಿನ. ಏಕೆಂದರೆ ಇಂದು ಶ್ರೀಕೃಷ್ಣ ಜನ್ಮಾಷ್ಟಮಿಯ ದಿನ ಮತ್ತು ಈ ದಿನವನ್ನು ಇನ್ನೂ ಶಕ್ತಿಶಾಲಿಯನ್ನಾಗಿ ಮಾಡಲು ಇಂದು ವೃದ್ಧಿಯೋಗವು ಬಂದಿದೆ. ಈ ದಿನ ನಾವು ಶ್ರೀಕೃಷ್ಣ ದೇವರನ್ನು ಪ್ರಸನ್ನಗೊಳಿಸುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ರಾಧಾಕೃಷ್ಣ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ರಘುನಾಥಾಚಾರ್ಯರು ಬರೆದಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಹಾಗೂ ಸಾಯಂಕಾಲದಲ್ಲಿ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ 100 ಸಹಸ್ರ ಪಟ್ಟು ಅಧಿಕ ಫಲ ಲಭಿಸುತ್ತದೆ. ಕಷ್ಟಗಳು ಬರುವ ಮೊದಲೇ ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ. ಶ್ರೀ ರಾಧಾಕೃಷ್ಣ ದೇವರ ಅಸೀಮಿತ ಕೃಪೆ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಯಾವುದೇ ರೀತಿಯ ತೊಂದರೆ ಇದ್ದರೂ ಅದು ತುಂಬಾ ಕಡಿಮೆ ಸಮಯದಲ್ಲಿ ಪರಿಹಾರವಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಜ್ಞಾಪಕ ಶಕ್ತಿಯನ್ನು ವೃದ್ಧಿಸಲು ಈ ಮನೆಮದ್ದು ಸಹಾಯ ಮಾಡುತ್ತದೆ. ಕುಂಬಳಕಾಯಿ ಬೀಜ ಹಾಗೂ ನೆನೆಸಿದ ಬಾದಾಮಿಯನ್ನು ಮಿಕ್ಸಿಯಲ್ಲಿ ಹಾಕಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಪೇಸ್ಟಿಂದ 1 ಚಮಚ ಪೇಸ್ಟನ್ನು ತೆಗೆದು, ಅದಕ್ಕೆ ಅರ್ಧ ಚಮಚ ಜೇನುತುಪ್ಪವನ್ನು ಹಾಕಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಸೇವಿಸಿ. ಹೀಗೆ ಪ್ರತಿದಿನ ಮಾಡುವುದರಿಂದ ಜ್ಞಾಪಕ ಶಕ್ತಿಯ ಜೊತೆ ತೂಕವು ಹೆಚ್ಚಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಜೈ ಶ್ರೀ ರಾಧಾಕೃಷ್ಣ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. यस्माद्विश्वाभिरामादिह जननविधौ सर्वनन्दादिगोपाः संसारार्तेर्विमुक्ताः सकलसुखकराः सम्पदः प्राप्तुरेव। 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 यस्माद्विश्वाभिरामादिह जननविधौ सर्वनन्दादिगोपाः। संसारार्तेर्विमुक्ताः सकलसुखकराः सम्पदः प्राप्तुरेव। यस्माद्विश्वाभिरामादिह जननविधौ सर्वनन्दादिगोपाः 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 संसारार्तेर्विमुक्ताः सकलसुखकराः सम्पदः प्राप्तुरेव।